ओम श्री गणेशाय नमः। श्री शिवरक्षा स्तोत्र विनियोगः। ओम अस्य श्री शिवरक्षा स्तोत्र मंत्रस्य याज्ञवल्क्य ऋषिः श्री सदाशिवो देवता अनुष्टुप् छन्दः। श्री सदाशिव प्रीत्यर्थं शिवरक्षा स्तोत्र जपे विनियोगः। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुरवर्गस्य साधनं गौरीविनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः। नयने मदनध्वंसी कर्णो सर्पविभूषण। घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः। जिह्वां वागीश्वरः पातु कंधरां क्षितिकंधरः। श्रीकण्ठः पातु मे कण्ठं स्कंधौ विश्वधुरंधरः। भुजौ भूभार संहर्ता करौ पातु पिनाकदृक्। हृदयं शंकरः पातु जठरं गिरिजापतिः। नाभिं मृत्युंजयः पातु कटिव्याघ्राजिनाम्बरः। सक्थिनी पातु दीनार्त शरणागतवत्सलः। उरु महेश्वरः पातु जानुनी जगदीश्वरः। जंघे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः। चरणौ करुणा सिन्धुः सर्वांगानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृते पठेत् स भुक्त्वा सकलान् कामान् शिव सायुज्यमाप्नुयात्। ग्रहभूत पिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात्। अभयंकर नामेदं कवचं पार्वतीपते। भक्त्या विभर्ति यः कंठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत्। प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुरवर्गस्य साधनं गौरीविनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः। नयने मदनध्वंसी कर्णो सर्पविभूषण। घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः। जिह्वां वागीश्वरः पातु कंधरां क्षितिकंधरः। श्रीकण्ठः पातु मे कण्ठं स्कंधौ विश्वधुरंधरः। भुजौ भूभार संहर्ता करौ पातु पिनाकदृक्। हृदयं शंकरः पातु जठरं गिरिजापतिः। नाभिं मृत्युंजयः पातु कटिव्याघ्राजिनाम्बरः। सक्थिनी पातु दीनार्त शरणागतवत्सलः। उरु महेश्वरः पातु जानुनी जगदीश्वरः। जंघे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः। चरणौ करुणा सिन्धुः सर्वांगानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृते पठेत् स भुक्त्वा सकलान् कामान् शिव सायुज्यमाप्नुयात्। ग्रहभूत पिशाचाद्यास्त्रैलोक्ये विचरन्ति ये
दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयंकर नामेदं कवचं पार्वती पते भक्त्या विभर्ति यः कंठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुरवर्गस्य साधनं गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषण घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां क्षितिकंधरः श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः भुजौ भूभार संहर्ता करौ पातु पिनाकदृक् हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युंजयः पातु कटिव्याघ्राजिनाम्बरः सक्थिनी पातु दीनार्त शरणागतवत्सलः उरु महेश्वरः पातु जानुनी जगदीश्वरः जंघे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणा सिन्धुः सर्वांगानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृते पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूत पिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयंकर नामेदं कवचं पार्वती पते भक्त्या विभर्ति यः कंठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुरवर्गस्य साधनं गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषण घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां क्षितिकंधरः श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः भुजौ भूभार संहर्ता करौ पातु पिनाकदृक् हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युंजयः पातु कटिव्याघ्राजिनाम्बरः सक्थिनी पातु दीनार्त शरणागतवत्सलः उरु महेश्वरः पातु जानुनी जगदीश्वरः जंघे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणा सिन्धुः सर्वांगानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृते पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूत पिशाचाद्यास्त्रैलोक्ये विचरन्ति ये
दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयंकर नामेदं कवचं पार्वती पते भक्त्या विभरति यः कंठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुरवर्गस्य साधनं गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषण घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां क्षितिकंधरः श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः भुजौ भूभार संहर्ता करौ पातु पिनाकदृक् हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युंजयः पातु कटिव्याघ्राजिनाम्बरः सक्थिनी पातु दीनार्त शरणागतवत्सलः उरु महेश्वरः पातु जानुनी जगदीश्वरः जंघे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणा सिन्धुः सर्वांगानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृते पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूत पिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयंकर नामेदं कवचं पार्वती पते भक्त्या विभरति यः कंठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुरवर्गस्य साधनं गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषण घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां क्षितिकंधरः श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः भुजौ भूभार संहर्ता करौ पातु पिनाकदृक् हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युंजयः पातु कटिव्याघ्राजिनाम्बरः सक्थिनी पातु दीनार्त शरणागतवत्सलः उरु महेश्वरः पातु जानुनी जगदीश्वरः जंघे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणा सिन्धुः सर्वांगानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृते पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूत पिशाचाद्यास्त्रैलोक्ये विचरन्ति ये
दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयंकर नामेदं कवचं पार्वतीपते भक्त्या विभर्ति यः कंठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुरवर्गस्य साधनं गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषण घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां क्षितिकंधरः श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः भुजौ भूभार संहर्ता करौ पातु पिनाकदृक् हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युंजयः पातु कटिव्याघ्राजिनाम्बरः सक्थिनी पातु दीनार्त शरणागतवत्सलः उरु महेश्वरः पातु जानुनी जगदीश्वरः जंघे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणा सिन्धुः सर्वांगानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृते पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूत पिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयंकर नामेदं कवचं पार्वतीपते भक्त्या विभर्ति यः कंठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुरवर्गस्य साधनं गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषण घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां क्षितिकंधरः श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः भुजौ भूभार संहर्ता करौ पातु पिनाकदृक् हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युंजयः पातु कटिव्याघ्राजिनाम्बरः सक्थिनी पातु दीनार्त शरणागतवत्सलः उरु महेश्वरः पातु जानुनी जगदीश्वरः जंघे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणा सिन्धुः सर्वांगानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृते पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूत पिशाचाद्यास्त्रैलोक्ये विचरन्ति ये
दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयंकर नामेदं कवचं पार्वतीपते भक्त्या विभर्ति यः कंठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुरवर्गस्य साधनं गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणं घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां क्षितिकंधरः श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः भुजौ भूभार संहर्ता करौ पातु पिनाकदृक् हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युंजयः पातु कटिव्याघ्राजिनाम्बरः सक्थिनी पातु दीनार्त शरणागतवत्सलः उरु महेश्वरः पातु जानुनी जगदीश्वरः जंघे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणा सिन्धुः सर्वांगानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृते पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूत पिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयंकर नामेदं कवचं पार्वतीपते भक्त्या विभर्ति यः कंठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुरवर्गस्य साधनं गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणं घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां क्षितिकंधरः श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः भुजौ भूभार संहर्ता करौ पातु पिनाकदृक् हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युंजयः पातु कटिव्याघ्राजिनाम्बरः सक्थिनी पातु दीनार्त शरणागतवत्सलः उरु महेश्वरः पातु जानुनी जगदीश्वरः जंघे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणा सिन्धुः सर्वांगानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृते पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूत पिशाचाद्यास्त्रैलोक्ये विचरन्ति ये
दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयंकर नामेदं कवचं पार्वतीपते भक्त्या विभर्ति यः कंठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुरवर्गस्य साधनम् गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणं घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां क्षितिकंधरः श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः भुजौ भूभार संहर्ता करौ पातु पिनाकदृक् हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युंजयः पातु कटिव्याघ्राजिनाम्बरः सक्थिनी पातु दीनार्त शरणागतवत्सलः उरु महेश्वरः पातु जानुनी जगदीश्वरः जंघे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणा सिन्धुः सर्वांगानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृते पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूत पिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयंकर नामेदं कवचं पार्वतीपते भक्त्या विभर्ति यः कंठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुरवर्गस्य साधनम् गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणं घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां क्षितिकंधरः श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः भुजौ भूभार संहर्ता करौ पातु पिनाकदृक् हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युंजयः पातु कटिव्याघ्राजिनाम्बरः सक्थिनी पातु दीनार्त शरणागतवत्सलः उरु महेश्वरः पातु जानुनी जगदीश्वरः जंघे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणा सिन्धुः सर्वांगानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृते पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूत पिशाचाद्यास्त्रैलोक्ये विचरन्ति ये
दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयंकर नामेदं कवचं पार्वतीपते भक्त्या विभर्ति यः कंठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुरवर्गस्य साधनम् गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणं घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां क्षितिकंधरः श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः भुजौ भूभार संहर्ता करौ पातु पिनाकदृक् हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युंजयः पातु कटिव्याघ्राजिनाम्बरः सक्थिनी पातु दीनार्त शरणागतवत्सलः उरु महेश्वरः पातु जानुनी जगदीश्वरः जंघे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणा सिन्धुः सर्वांगानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृते पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूत पिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयंकर नामेदं कवचं पार्वतीपते भक्त्या विभर्ति यः कंठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुरवर्गस्य साधनम् गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणं घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां क्षितिकंधरः श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः भुजौ भूभार संहर्ता करौ पातु पिनाकदृक् हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युंजयः पातु कटिव्याघ्राजिनाम्बरः सक्थिनी पातु दीनार्त शरणागतवत्सलः उरु महेश्वरः पातु जानुनी जगदीश्वरः जंघे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणा सिन्धुः सर्वांगानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृते पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूत पिशाचाद्यास्त्रैलोक्ये विचरन्ति ये
दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयंकर नामेदं कवचं पार्वतीपते भक्त्या विभर्ति यः कंठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुरवर्गस्य साधनम् गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणं घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां क्षितिकंधरः श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः भुजौ भूभार संहर्ता करौ पातु पिनाकदृक् हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युंजयः पातु कटिव्याघ्राजिनाम्बरः सक्थिनी पातु दीनार्त शरणागतवत्सलः उरु महेश्वरः पातु जानुनी जगदीश्वरः जंघे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणा सिन्धुः सर्वांगानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृते पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूत पिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयंकर नामेदं कवचं पार्वतीपते भक्त्या विभर्ति यः कंठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुरवर्गस्य साधनम् गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणं घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां क्षितिकंधरः श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः भुजौ भूभार संहर्ता करौ पातु पिनाकदृक् हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युंजयः पातु कटिव्याघ्राजिनाम्बरः सक्थिनी पातु दीनार्त शरणागतवत्सलः उरु महेश्वरः पातु जानुनी जगदीश्वरः जंघे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणा सिन्धुः सर्वांगानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृते पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूत पिशाचाद्यास्त्रैलोक्ये विचरन्ति ये
दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयंकर नामेदं कवचं पार्वती पते भक्त्या विभरति यः कंठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्।